ॐ तत्सत् कठोपनिषत् ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ उशनः वै वायश्रवसः सर्ववेदसं ददौ तस्यः नचिकेता नाम पुत्र आस तग्गुंह कुमारग्गुं सन्तं दक्षिणासु नियमानासु श्रद्धाविवेश सोमन्यत पीतोदका जग्धतृणा दुग्धदोहा निरिन्द्रियाः अनन्दा नाम ते लोकास्तान् स गच्छति ताददत् सहोवाच पितरं तत्कस्मै मां दास्यसीति द्वितीयं तृतीयं तग्गुंहोवाच मृत्यवे त्वां ददामीति बहूनामेमि प्रथमो बहूनामेमि मध्यमः किग्गुं स्विद्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पच्यते सस्यमिव जायते पुनः वैश्वानरः प्रविशत्यतिथिर्ब्राह्मणो गृहान् तस्यैताग्गुं शान्तिं कुर्वन्ति हरवैवश्वतोदकम् आशा प्रतीक्षे सङ्गदग्गुं सूनृतां चेष्टापूर्ते पुत्रपशुग्गुं स सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसो यस्यानश्नन्वसति ब्राह्मणो गृहे तिश्रो रात्रिर्यदवात्सीर्गृहे मे नश्नन् ब्रह्मन्नतिथिर्मनुष्नमस्यः नमस्ते अस्तु ब्रह्मन् स्वस्ति मेऽस्तु तस्मात् प्रति त्रीन् वरान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्याद् वीतमन्युर्गौतमो माभिमृत्यो त्वत्प्रसिष्टं माभिवदेत् प्रतीत एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्ताद्भविता प्रतीत औद्दालिगिरारुणिर्मत्प्रसृष्टः सुखग्गुं रात्रिः शयिता वीतमन्युः स्त्वां ददृशिवान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोके न भयं किञ्च नास्ति न तत्र त्वं न जरया विभेदि उहे तीर्त्वा शनया पिपासे शोकातिगो मोदते स्वर्गलोके सत्त्वमग्निगुं स्वर्गमध्येषि मृत्यो प्रब्रूहि तग्गुं श्रद्धदानाय मह्यं स्वर्गलोका अमृतत्वं भजन्त एतद्द्वितीयेन वृणे वरेण प्रते ब्रवीमि तदु मे निबोध स्वर्गमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमथो प्रतिष्ठां विद्धि त्वमेतन्निहितं गुहायां लोकादिमग्निं तमुवाच तस्मै या इष्टका यावतीर्वा यथा वा स चापि तत्प्रत्यपदद्यथोक्त मथास्य मृत्युः पुनरेवाहतुष्टः तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः तथैव नाम्ना भवितायमग्निः शृङ्कां च मामनेकरूपां गृहाण तृणाजिगेतस्त्रिविरेत्य सन्धिं त्रिकर्म कृत्तरति जन्म मृत्यु ब्रह्मजज्यं देवमीड्यं विदित्वा निचाये माग्गुं शान्तिमत्यन्तमेति तृणाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वांश्चिनुते नाचिकेतम्
समृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके। एष तेऽग्निर्नचिकेतः स्वर्ग्योऽयमब्रणीथ द्वितीयेन वरेण एतमग्निम् तथैव प्रवक्ष्यन्ति जनासस्तृतीयम् वरम् नाचिकेतो वृणीष्व। येयम् प्रेते विजिगित्सा मनुष्येऽस्तीत्येके नायमस्तीति चैके। एतद्विद्यामनुशिष्टस्त्वयाहम् वराणामेष वरस्तृतीयः। देवैरत्रापि विचिकित्सितम् पुरा न हि सुविज्ञेयमणुरेष धर्मः। अन्यम् वरम् न चिकेतो वृणीष्व मामोपरोत्सीरतिमाश्रिजैनम्। देवैरत्रापि विचिकित्सितम् किल त्वम् च मृत्यो यन्न सुविज्ञेयमात्थ। वक्ता चास्य त्वादृगण्यो न लभ्यो नान्यो वरस्तुल्य एतस्य कश्चित्। सतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्ति हिरण्यमश्वान् भूमेर्महदायतनम् वृणीष्व। स्वयं च जीव शरदो यावदिच्छसि एतत्तुल्यम् यदि मन्यसे वरम् वृणीष्व वित्तम् चिरजीविकाम् च। महाभूमौ नचिकेतस्त्वमेधि कामानाम् त्वा कामभाजम् करोमि। ये ये कामा दुर्लभा मर्त्यलोके सर्वान् कामाग्गुंश्छन्दतः प्रार्थयस्व। इमा रामाः सरथाः सतूर्या न हीदृशा लम्भनीया मनुष्यैः। आभिर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणम् मानुप्राक्षीः। शोभावामर्त्यस्य यदन्तकैतत्सर्वेन्द्रियाणाम् जरयन्ति तेजः। अपि सर्वम् जीवितमल्पमेव तथैव तवैव बाहास्तव नृत्यगीते। न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्त्वा। जीविष्यामो यावदीशिष्यसि त्वम् वरस्तु मे वरणीयः स एव। अजीर्यताममृतानामुपेत्य जीर्यन्मर्त्यः क्वाधः स्थः प्रजानन्। अविद्यायन्वर्णरतिप्रमोदा दनति दीर्घे जीविते को रमेत। यस्मिन्निदम् विचिकित्सन्ति मृत्यो यत्साम्पराये महति ब्रूहि नस्तत्। योऽयम् वरो गूढमनुप्रविष्टो नान्यम् तस्मान्नचिकेता वृणीते। इति प्रथमाध्याये प्रथमावल्ली। अन्यच्छ्रेयोऽन्यदुत्तव प्रेयस्ते उभे नानार्थे पुरुषगुंसिनीतः। तयोः श्रेय आददानस्य साधु भवति हीयतेऽर्थाद्य उप्रेयो वृणीते। श्रेयश्च प्रेयश्च मनुष्यमेतस्तौ सम्परीत्यपि विनक्ति धीरः। श्रेयो हि धीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमौ वृणीते। सत्त्वम् प्रियान् प्रियरूपाग्गुंश्च कामान् विध्यायन् नचिकेतोऽत्यस्राक्षी। नैताम् शृङ्काम् वित्तमयीमवाप्तो यस्याम् मज्जन्ति बहवो मनुष्याः। दूरमेते विपरीते विशुचि अविद्याया च विद्येति ज्ञाता। विद्याभीप्सितम् नचिकेतसम् मन्ये न
नत्वा कामा बहवो लोलुपन्तः अविद्यायाम् अन्तरे वर्तमानाः स्वयं धीराः पण्डितं मन्यमानाः दन्द्रम्यमाणाः पर्यन्ति मूढा अन्धेनैव नीयमाना यथान्धाः न साम्परायः प्रतिभाति बालम् प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानी पुनः पुनर्वशमापद्यते मे श्रवणयापि बहुवीर्यो न लभ्यः शृण्वन्तोऽपि बहवो यं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धाश्चर्यो ज्ञाता कुशलानुशिष्टः न नरेणावरेण प्रोक्त एष सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्त्यणीयान्यतर्क्य मणुप्रमाणात् नैषा तर्केण मतिराभनेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठ यां त्वमापः सत्यधृतिर्वतासि त्वादृङ्गो भूयान्नचिकेतः पृष्टा नैषा तर्केण मतिरापनेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठ यां त्वमापः सत्यधृतिर्वतासि त्वादृङ्गो भूयान्नचिकेतः प्रष्टा जानाम्यहग्गुंशेऽवधिरित्य नित्यम् नह्यध्रुवैः प्राप्यते हि ध्रुवम् तत् ततो मया नचिकेतश्चितोऽग्निरनित्यैर्द्रव्यैः प्राप्तवानस्मि नित्यम् कामस्याप्तिम् जगतः प्रतिष्ठाम् कृतोरानन्द्यमभयस्य पारम् स्तोमम् महदुरुगायम् प्रतिष्ठाम् दृष्ट्वा धृत्या धीरो नचिकेतो अत्यस्राक्षीः तम् दुर्दर्शम् गूढमनुप्रविष्टम् गुहाहितम् गौहरेष्ठम् पुराणम् अध्यात्मयोगाधिगमेन देवम् मत्वा धीरो हर्षशोकौ जहाति एतच्छ्रुत्वा सम्परिगृह्यमर्त्यः प्रव्रीहधर्म्यमणुमेतमाप्य समोदते मोदनीयग्गुं हि लब्ध्वा विवृतग्गुं सद्म नचिकेतसं मन्ये अन्यत्र धर्मादन्यत्राधर्मा दन्यत्रास्मात् कृता कृतात् अन्यत्र भूताच्च भव्याच्च यत्तत्पश्यसि तद्वद सर्वे वेदा यत्पदमामनन्ति तपाग्गुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यम् चरन्ति तत्ते पदग्गुं सङ्ग्रहेण ब्रवीम्योमित्येतत् एतद्ध्येवाक्षरम् ब्रह्म एह्येतद्ध्येवाक्षरम् परम् एतद्ध्येवाक्षरम् ज्ञात्वा यो यदिच्छसि तस्य तत् एतदालम्बनगुं श्रेष्ठ मे तदालम्बनम् परम् एतदालम्बनम् ज्ञात्वा ब्रह्मलोके महीयते न जायते म्रियते वा विपश्चिन्नायङ्कुतश्चिन्न बभूव कश्चित् अयो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे हन्ता चेन्मन्यते हन्तुम् हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतो नायम् हन्ति न हन्यते अणोरणीयान्महतो महीयानात्मास्य जन्तोर्निहितो गुहायाम् तमक्रतुः पश्यति वीतशोको
धातुः प्रसादान् महिमानमात्मनः आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति अशरीरग्ं शरीरेष्वनवस्थेष्वस्थितम् मान्तं विभुमात्मानं मत्वा धीरो न शोचति नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्य स्तस्यैष आत्मा विवृणुते तनूग्ं स्वाम् नाविरतो दुश्चरितान्नाशान्तो नासमाहितः नाशान्तमानसो वापि प्रज्ञानेनैनमाप्नुयात् यस्य ब्रह्मचक्षत्रं चोभे भवत ओदनः मृत्युर्यस्योपसेचनं कैत्था वेद यत्र सः इति प्रथमाध्याये इति प्रथमे अध्याये द्वितीया बल्ली ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छायातपौ ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिणाचिकेताः यस्येतुरीजानामक्षरं ब्रह्म यत्परम् अभयं तितीर्षदां पारं नाचिकेतगुं शके महि आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानाहुर्विषयांस्तेषु गोचरान् आत्मेन्द्रियमनो युक्तं भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवत्ययुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव सारथेः यस्त्वविज्ञानवान् भवत्यमनस्कः सदा शुचिः न स तत्पदमाप्नोति सग्ं सारं चाधिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्माद् भूयो न जायते विज्ञानसारथिर्यस्तु मनः प्रग्रहवान् नरः सोऽध्वनः परमाप्नोति तद्विष्णोः परमं पदम् इन्द्रियेभ्यः परा ह्यर्था अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिर् बुद्धेरात्मा महान् परः महतः परमव्यक्तमव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परा गतिः एष सर्वेषु भूतेषु गूढोत्मानः प्रकाशते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्छेद्वाङ्मनसि प्राज्ञ स्तद्यच्छेज्ञान आत्मनि ज्ञानमात्मनि महति नियच्छेत् तद्यच्छेच्छान्त आत्मनि उत्तिष्ठत जाग्रत प्राप्य परान्निबोधत क्षुरस्य धारा निशिता दुरत्यया
దుర్గం బధస్తత్ కవయో వదంది అశబ్దమస్పర్శమరూపమవ్యయం తథారసం నిత్యమగంధవచ్చయత్ అనాద్యనందం మహతః పరం ధ్రువం నిచాయ్య తన్మృత్యుముఖాత్ ప్రముచ్యతే నాచికేతముపాఖ్యానం మృత్యు ప్రోక్తగ్గుం సనాతనం ఉక్త్వా శ్రుత్వా చ మేధావీ బ్రహ్మలోకే మహీయతే యో ఇమం పరమం గుహ్యం శ్రావయేద్ బ్రహ్మ సంసది ప్రయతః శ్రాద్ధకాలే వా తదానంత్యాయ కల్పతే తదానంత్యాయ కల్పత ఇది ఇది ప్రథమాధ్యాయే తృతీయావల్లీ ఇది ప్రథమోధ్యాయ సమాప్తః. పరాంజిహాని వ్యతృణత్ స్వయంభూస్తస్మాత్ పరాం పశ్యతి నాంతరాత్మన్ కశ్చిద్ ధీర ప్రత్యగాత్మానమైక్ష దావృత్త చక్షూరమృతత్వమిచ్ఛన్. పరాజః కామాననుయంతి వాలాస్తే మృత్యోరియంతి వితతస్య పాశం అథ ధీరా అమృతత్వం విదిత్వా ధ్రువమధ్రువేష్విహన ప్రార్థయందే. యేన రూపం రసం గంధం శబ్దాన్ స్పర్శాంశ్చ మైథునాన్ ఏతేనైవ విజానాది కిమత్ర పరశిష్యత ఏతద్వైతత్. స్వప్నాంతం జాగరితాంతం చోభౌ యేనానుపశ్యతి మహాంతం విభుమాత్మానం మత్వా ధీరో న శోచతి. యా ఇమం మధ్వదం వేద ఆత్మానం జీవమంతికాత్ ఈశానం భూతభవ్యస్య నాతతో విజుగుప్సత ఏతద్వైతత్. యః పూర్వం తపసో జాతమధ్వ్యః పూర్వమజాయత గుహాం ప్రవిశ్య తిష్ఠంతం యో భూతేభిర్వ్యపశ్యత ఏతద్వైతత్. యా ప్రాణేన సంభవత్యదిర్దేవతామయీ గుహాం ప్రవిశ్య తిష్ఠంతి యా భూతేభిర్వ్యజాయత ఏతద్వైతత్. అరణ్యోర్నిహితో జాతవేదా గర్భ ఇవ సుభృతో గర్భిణీభిః దివే దివ ఈడ్యో జాగ్రివద్భిర్ హవిష్మద్భిర్ మనుష్యేభి రగ్ని రేతద్వైతత్. యతశ్చోదేతి సూర్యోస్తం యత్ర చ గచ్చతి తం దేవా సర్వేర్పితాస్తదునాత్యేతి కశ్చన ఏతద్వైతత్. యదేవేహ తదముత్ర యదముత్ర తదన్విహ మృత్యోః స మృత్యుమాప్నోతి య ఇహ నానేవ పశ్యతి. మనసైవేదమాప్తవ్యం నేహ నానాస్తి కించన మృత్యోః స మృత్యుం గచ్చతి య ఇహ నానేవ పశ్యతి. అంగుష్ఠమాత్రః పురుషో మధ్యాత్మని తిష్ఠతి ఈశానో భూతభవ్యస్య న తతో బిజుగుప్సత ఏతద్వైతత్. అంగుష్ఠమాత్రః పురుషో జ్యోతిరివాధూమకః ఈశానో భూతభవ్యస్య స ఏవాద్య స ఊష్వ ఏతద్వైతత్. యథోదకం దుర్గే వృష్టం పర్వతేషు విధావతి ఏవం ధర్మాన్ పృథక్ పశ్యన్ స్థానేవాను విధావతి. యథోదకం శుద్ధే శుద్ధమాసిక్తం తాదృగేప భవతి ఏవం మునేర్బిజానత ఆత్మా భవతి గౌతమ ఇతి
द्वितीये अध्याये चतुर्थी वल्ली समाप्ता। पुरमेकादशद्वार मजस्यावक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यत एतद्वैतत्। हग्गुंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिषदधिर्द्रोणसत् नृषद्वरसत् ऋतसद्व्योमसदब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत्। ऊर्ध्वं प्राणमुन्नयत्यपानं प्रत्यगत्स्यति मध्ये वामनमासीनं विश्वे देवा उपासते। अस्य विसृग्गुं समानस्य शरीरस्थस्य देहिनः देहाद् विमुच्यमानस्य किमत्र परिशिष्यत एतद्वैतत्। न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेताबुपाश्रितौ। हन्ततो इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनम् यथा च मरणं प्राप्य आत्मा भवति गौतम। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम्। य एष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्मिमाणः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते। तस्मिल्लोकाः श्रिताः सर्वे तदुनात्येति कश्चन एतद्वैतत्। अग्निर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च। वायुर्यथैको भुवनं प्रविष्टो रूपं रूपं प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपं रूपं प्रतिरूपो बहिश्च। सूर्यो यथा सर्वलोकस्य चक्षुर्न लिप्यते चाक्षुषैर्बाह्यदोषैः एकस्तथा सर्वभूतान्तरात्मा न लिप्यते लोकदुःखेन बाह्यः। एको वशी सर्वभूतान्तरात्मा एकं रूपं बहुधा यः करोति तमात्मस्थं येनुपश्यन्ति धीरास्तेषाग्गुं सुखग्गुं शाश्वतं नेतरेषाम्। नित्यो नित्यानां चेतनश्चेतनानामेको बहूनां यो विदधाति कामान् तमात्मस्थं येनुपश्यन्ति धीरास्तेषां शान्तिः शाश्वती नेतरेषाम्। तदेतदिति मन्यन्ते निर्देश्यं परमं सुखं कथं नु तद्विजानीयां किमु भाति विभाति वा। न तत्र सूर्यो भाति न चन्द्रतारकं नेमाभिद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। इति द्वितीये अध्याये पञ्चमी वल्ली समाप्ता। ऊर्ध्वो मूलो वाक्शाख एषोऽश्वत्थः सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते। तस्मिल्लोकाः श्रिताः सर्वे तदुनात्येति कश्चन एतद्वैतत्। यदिदं किञ्च जगत्सर्वं प्राण एजति निःश्रितं
महद्भयं वज्रमुद्यतं यो एतद्विदुरमृतास्ते भवन्ति भयादस्याग्निस्तपदि भयात्तपदि सूर्यः भयादिन्द्रश्च वायुश्च मृत्युर्धावति पञ्चमः इह चेदशगद्धोद्धुम् इह चेदशगद्बोद्धुम् प्राक्शरीरस्य विश्रसः ततः सर्गेषु लोकेषु शरीरत्वाय कल्पते यथा दर्शे तथात्मनि यथा स्वप्ने तथा पितृलोके यथा सुपरीवदृशे तथा गंधर्वलोके छायातपयोरिव ब्रह्मलोके इन्द्रियाणां पृथग्भाव मुदयास्तमयौ जयत् पृथगुत्पद्यमानानां मत्वा धीरो न शोचति इन्द्रियेभ्यः परं मनो मनसः सत्त्वमुत्तमं सत्त्वादधिमहानात्मा महतो व्यक्तमुत्तमम् अव्यक्तात्तु परः पुरुषो व्यापको लिङ्ग एव च यज्ञात्वा मुच्यते जन्तु रमृतत्वञ्च गच्छति न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषी मनसाभिकृप्तो यो एतद्विदु रमृतास्ते भवन्ति यदा पञ्चावतिष्ठन्ते ज्ञानानि मनसा सह बुद्धिश्च न विचेष्टति तामाहु परमां गतिम् ताम् योगमिति मन्यन्ते स्थिरामिन्द्रियधारणम् अप्रमत्तास्तदा भवति योगो हि प्रभवाप्ययौ नैव वाचा न मनसा प्राप्तुम् शक्यो न चक्षुषा अस्तीति ब्रुवतोऽन्यत्र कथम् तदुपलभ्यते अस्तीत्येवोपलब्धव्य स्तत्त्वभावेन चोभयोः अस्तीत्येवोपलब्धस्य तत्त्वभावः प्रसीदति यदा सर्वे प्रमुच्यन्ते कामायेस्य हृदि स्थिताः अथ मर्त्यो मृतो भवत्यत्र ब्रह्म समश्नुते यदा सर्वे प्रभिद्यन्ते हृदयस्येय ग्रन्थयः अथ मर्त्यो मृतो भवतीत्येतावदनुशासनम् शतं चैका च हृदयस्य नाड्य स्थासां मूर्धानमभिनिश्रितैका तयोर्ध्वमायान्न मृतत्वमेति विश्वङ्गन्या उत्क्रमणे भवन्ति अङ्गुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाच्छरीरात् प्रबृहेन्मुञ्जाधिवेशिकां धैर्येण तं विद्याच्छुक्रममृतम् तं विद्याच्छुक्रममृतमिति मृत्युप्रोक्तां नचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नं ब्रह्मप्राप्तो विरजोऽभूद्विमृत्युरन्योऽप्येवं यो विदध्यात्ममेव इति द्वितीयेऽध्याये षष्ठी वल्ली समाप्ता इति द्वितीयोऽध्यायः ॐ सहनाभवतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति यजुर्वेदीय कठोपनिषत्समाप्ता।
हरि ओम तत्सत् हरि ओम।